हरिः ओम्। अथ अष्टमङ्गलाचरणम्। ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्ष मङ्गलायस्तनो हरिः मङ्गलं लक्ष्मणभ्राता मङ्गलं जानकीश्वरः मङ्गलं शुभदो राम मङ्गलं हनुमत्प्रियः मङ्गलं परमानन्दो मङ्गलं परमेश्वरः मङ्गलं श्रीपद्मनाभो मङ्गलं पद्मलोचनः मङ्गलं करुणासिन्धो मङ्गलं विश्वपालकः मङ्गलं सच्चिदानन्दो मङ्गलं जगदीश्वरः मङ्गलं श्रीरङ्गनाथो मङ्गलं पुरुषोत्तमः मङ्गलं कमलाकान्तो मङ्गलं भक्तवत्सलः मङ्गलं भगवान् कृष्णो मङ्गलं विश्वजीवनः मङ्गलं माधवे धीरो मङ्गलं धरणीधरः मङ्गलं राधिकाकान्तो मङ्गलं देवकीसुतः मङ्गलं देवदेवेश